अहमृते निश्चितः प्राणो हृदये प्रणयंहति अहमृते अमृतं ब्रह्मणि यो मे चक्षुषुश्रुते अहमृते अमृतं ब्रह्मणि जम्बै सर्वाः चयादधान्यः असौ यस्थाम्रोरुण उदबभृश्चुमङ्गलः एषेमागुं रुद्रा अभितो वृक्षुश्रुता सकस्य शोभैषागुं गेडयीर्मये असौ यो वसर्पति लीलग्रीवो विलोहितः उदैनं गोपादुषन्नदुषन्नौषधीनां पतये नमो चैर्घोषायाक्रन्दय देवतीनां पतये नमो कृष्णवीराय तावदे सत्त्वनां पतये नमः नमः सहमानाय दिव्यादिनारेश्म्याय च नमो वास्तव्याय वास्तुवाय च नमः शोभाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्गाय च वसुपदे क्षीयमामृताः यो रुद्रो अग्नव्योऽप्सुयवोषधीषु यो रुद्रो विश्वभुवनाभिवेश तस्मै रुद्राय नमो अस्तु तमुष्टियः शुशुषुषन् वायो विश्वस्य क्षयदिवेशजस्य यश्वाः महेशोः मनसाय रुद्रं नमोः भृत्येवमसुरं ध्रुवस्य अयं मे हस्तो भगवानयं मे भगवत्तरः अयं मे विश्ववेः शिरोयं शिवाविमर्शनः एते वाजस्व मे प्रसवस्व मे प्रयदिस्व मे प्रतिदिस्व मे कृदिस्व मे श्रोदस्व एकाच मे धिश्च मे पञ्च च मे सप्त च मे नव च मे एकादश त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च विश्वदः परमान् नित्यं विश्वं नारायणं हरिं पदिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतम् नारायण परो ज्योतिरात्मा नारायणः परः नारायण परो ध्यादाध्यानं नारायण परः जगत्सर्वं भुवेम वयं पुत्रमतिधेर्यो आत्रस्थित्रमध्यमानसुरचित्राजां भक्षेत्याः भगप्रणेदर्भग सत्यनाथो भगप्रणो जनय गोभिरश्वै भगप्रणर्विर्वन्दस्याम उदोदिता तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्म शिवो मे अस्तु सदा शिवो हिरण्यवागवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपदये अम्बिकापदये उमापदये पशुपदये नमो नमः सत्यं परब्रह्म पुरुषं कृष्णपिङ्गलम् उद्भरेदं विरूपाक्षं विश्वरूपाय वै नमो नमः सर्वमिदं जगत् सर्वशङ्कस्य सूर्यस्य धर्म ब्रह्म प्रजापति भूतं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये तस्तं वदिष्ये तस्मादभिनवस्तरणमुपस्तरणमुपस्तरणमङ्गलमेव जूनां भूयासमस्तरणमहं जयायैव जूनां भूयासं प्राणाभानो मृत्युमाभागं प्राणाभानो मामाहासिष्टं मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं जैवेभ्यो मुष्यदपद आयतनम् एवं वेद आयतनवान् भवति आयतनवान् भवति चन्द्रमस आयतनं वेद आयतनवान् तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम्
ॐ तद्गुरोर्नमः